ओम नारायण। अत्र कथमो भाष्यभागः उच्यते 30 पंच अदे 35 भाष्यभागः उच्यते। तत्र विविध ततः एव विराट पुरुषात् विराट पुरुषस्य देहात् सुशिरमित्युक्ते स्थानम्, अवयवः, स्थानं, किमपि स्थानं, तस्य विविधस्थानानि सन्ति तस्य शरीरे। तस्य स्थानात् स्थानम् इन्द्रियं तदधिष्ठानदेवता च, स्थानम् इन्द्रियम् अधिष्ठानदेवता च एवम् एकैकः वर्ण्यते। कतिपयस्थानानि इन्द्रियाणि उक्तानि, अनन्तरं कियत्पर्यन्तं मुखात् वाक् इति तत् पठामि। तस्मात् निर्भिन्नात् मुखात् वाक् वाकभूत् तथा नासिके निरभिद्येताम्। नासिका इत्युक्ते किमपि स्थानं, नासिकाभ्यां प्राणः, प्राणः इति इन्द्रियं, प्राणाद् वायुः, वायुः इति तत्र देवता, वायुः इति देवता उच्यते। नासिकाभ्यां प्राणः इति नासिका इति स्थानम् अथवा गोलकम् उच्यते। संस्कृतभाषायां गोलकं, गोलकम् इत्युक्ते दत् लोकेशन्, तत् स्थानं। तस्मिन् स्थाने प्राणः, प्राणः इति इन्द्रियं, प्राणेन किं भवति? घ्राणं। तत्र उभयमप्यस्ति, प्राणरूपः पुनः घ्राणेन्द्रियञ्च उभयमप्यस्ति। अस्तु, प्राणः तथा प्राणाद् वायुः इति अनन्तरं वाक्यं पठ। सर्वेषाम् एवं विविधदेवतानां विविध इन्द्रियाणां सामान्यार्थः उच्यते भाष्यकारेण। सर्वत्र अधिष्ठानं कारणं देवता च। सर्वत्र इत्युक्ते सर्वेषु अत्र वर्णितेषु विविधस्थानेषु इदं सामान्यम् अंशम्, अयं सामान्यः अंशः। कस्सः? अधिष्ठानम्। अधिष्ठानम् इत्युक्ते तत् स्थानम्, अधिष्ठानमिति लोकेशन्, स्थानं। करणमिति इन्द्रियं, तदधिष्ठानदेवता च। एवम् अधिष्ठानं कारणं देवता च इति त्रयं क्रमेण निर्भिन्नम् इति सर्वेषाम् एतत् सामान्यतात्पर्यम्। एतत् वाक्यम् आदौ वक्तव्यम् आसीत् अथवा अन्ते वक्तव्यम् आसीत्, भाष्यकारैः मध्ये उक्तं, तथापि तस्य तात्पर्यबोधकं निखिलस्य मन्त्रस्य तात्पर्यबोधकं वाक्यमिदम्। एवं किल? अत्र सर्वत्र इत्युक्ते सर्वेषु वाक्येषु अधिष्ठानमुच्यते, कारणमुच्यते, देवता च। एतत् त्रयं क्रमेण निर्भिन्नम् इति। एतत् त्रयेण इत्युक्ते क्रमेण इत्युक्ते त्रयमपि। अनन्तरं पश्य, अक्षिणी इक अनन्तरं विस्तरेण नोच्यते। मन्त्रे अस्ति पश्य, अक्षिणी निरभिद्यताम्। अक्षिणे, अक्षिणी हेळबेकु। अक्षिणे किमर्थम् उक्तम्? अक्षिणे उक्तं किम्? अक्षिणी कन्नडभाषायां किमस्ति? अक्षिणी, अत्र मुद्रणदोषः। अदे अक्षिणी, अक्षिणे इति अभूत् मम मन्त्रे। अक्षिणी इति भवेत्, अयं मुद्रणदोषः। कुत इति चेत् अक्षि इति नकारान्तशब्द इव। अक्षिणी, अक्षिणी। अक्षिणी इति द्विवचनशब्दः, द्विवचनान्तः। अक्षिणी निरविद्येतां, तत् स्थानम्। अक्षिभ्यामिदे अक्षिभ्यां मन्त्रः कन्नडभाषायां। पेज नंबर ब्रूहि। 41।
ओ तत्रापि पाठभेदो अस्ति। ಈಗ ನಾನು ನೋಡಿಕೊಂಡು ಹೇಳ್ತೀನಪ್ಪ. ಸ್ವಾಮೀಜಿ ಅದರ ಕುರಿತು ಪಾಠ ಕುರಿತು ಏನಾದರೂ ಹೇಳಿದ್ದಾರಾ ಅಥವಾ ಸುಮ್ಮನೆ ಪ್ರಿಂಟ್? निरभिद्येताम् अक्षिभ्याम् इदे तृतीयटिप्पणमस्ति। अक्षिभ्याम् इति अस्ति। अक्षिभ्याम् इति वाणीविलासपाठः इति टिप्पणे दत्तम्। अक्षिभ्याम् इति श्रीचरणैरुच्यते। आ ಮೂಲಮಂತ್ರ ನೋಡು ಕನ್ನಡ ಭಾಷಾಯಾಂ ಎಲ್ಲಿ ಕಾಮ ಎಲ್ಲಿ ಫುಲ್ ಸ್ಟಾಪು ಅದು ಏನಾದರೂ ಅಸ್ತಿ ಕಿಂ? ಅದು ಓದುವುದು ಹೇಗೆ, ಯಾರಿಗೆ ಅರ್ಥವಾಗಬೇಕದು? ತಮಭ್ಯತಪತು ತಸ್ಯಾಭಿ ತಪ್ತಸ್ಯ ಮುಖನ್ನಿರ್ವಿದ್ಯತ ಯಥಾಂಡಂ. ಯಥಾಂಡಂ ಅನಂತರಂ ಓಕೆ. ಮುಖಾದ್ವಾಗ್ವಾಚೋ ಅಗ್ನಿರ್ಹಿ. ನಾನು ಏನೋ ಇಲ್ಲಿ ಮಾಡಿದ್ದೀನಿ, ಇದೆಲ್ಲ ಉಲ್ಟಾ ತಿಲ್ಟಾ ಆಯಿತು. ಓಕೆ, ಇದು ಅನಂತರ ಈಗೇನು ಮಾಡೋಕ್ಕಾಗಲ್ಲ. ನಾನು ಸಂಸ್ಕೃತೆ ಅಕರವಂ ಅತ್ರ ಪಾಠಭೇದೋ ಅಸ್ತಿ. तो अक्षिभ्याम् इति श्रीचरणानां पाठः, अक्षिभ्याम् इति वाणीविलासपाठः। अस्तु, अक्षिभ्यां चक्षु दक्षिणामूर्ति कः? ओ उधर महेश इन्स्टिट्यूट। ओके. दक्षिणामूर्ति मठ, दक्षिणामूर्ति प्रकाशनं न भवति। दक्षिणामूर्ति इति मठस्य नाम, तत् प्रकाशनस्य नाम महेश अनुसंधान, महेश संस्थान अथवा महेश अनुसंधानम्। अस्य पश्य मूलमंत्रे अक्षिणी निरभिद्येताम् अक्षिभ्यां चक्षुः। तत्रापि मुद्रण मम ग्रंथे दोषाः सन्ति, मुद्रणदोषाः ಅಲ್ಲಿ ಝೀರೋಸ್ ಬಂದುಬಿಟ್ವೆ ನೋಡಿ. ಸೊ अक्षिभ्यां चक्षुः ಕಾಮ चक्षुषः आदित्यः, तत्र पूर्णविरामो भवेत्। चक्षुषः आदित्यः इति। कर्णौ निरभिद्येतां, तत्र अल्पविराम एव भवेत् मूलमन्त्रे। कर्णाभ्यां श्रोत्रं, श्रोत्रात् दिशः, तत्र पूर्णविरामो भवेत्। त्वं निरभिद्यत, अत्र काम। त्वचो लोमानि लोमभ्यः ओषधि वनस्पतयः, अत्र पूर्णविरामः। एवं यथा मम अन्वये कृतं तथैव भवतु। अनन्तरं किं? हृदयं निरभिद्यत कामा भवेत्। हृदयान् मनः, मनसश्चन्द्रमा इति पूर्णविरामः। अनन्तरं नाभिः निरभिद्यत, अल्पविरामः। ताभ्याम् अपानः, अपानाद् मृत्युः। अनन्तरं शिश्नं निरभिद्यत, अल्पविरामः। शिश्नाद् रेतः, रेतसो आपः इत्येवं मन्त्रः। तथैव यथा मन्त्रे अस्ति तथैव अन्वयेऽप्यस्ति। अस्तु, भाष्यं पठ। भाष्यम् आगच्छावः। अक्षिणी, अक्षिणी अधिकृत्य अक्षिणी इति दीर्घमस्ति। भाष्यकाराणां पाठः अक्षिणी इति दीर्घपाठो अस्ति। अत एव तदानुगुण्येन श्रीचरणैः मूलमन्त्रे अपि अक्षिणी एव गृहीता। भाष्यकारैः अक्षिणी इति कृता अस्ति। भाष्यकारपाठः एव श्रीचरणानां विशेषतया आदरणीयो अभूत्। अत एव अक्षिणी, अक्षिणी इति शब्दमात्रमत्र गृहीतं। तद् पूर्णं वाक्यं वा तस्य व्याख्यानं वा न कृतं भाष्यकारैः। अत एव अक्षिणी इति तस्य पूर्णं वाक्यं पठामि। मन्त्रं दृष्ट्वा अक्षिणी निरभिद्येताम् अक्षिभ्यां चक्षुः, चक्षुषः आदित्यः। अक्षिणी इति स्थानम्, अधिष्ठानम्। अक्षिणी सामान्यतया वयं तु अक्षि इत्यनेन चक्षुरेव वदामः।
वयं तु सामान्यार्थे, अत्र तु अक्षिशब्दः तत् अधिष्ठानार्थे तत् स्थानार्थे गोलकार्थे प्रयुक्तः। अक्षिणी निरभिद्येताम् अक्षीभ्यां चक्षुः इन्द्रियमत्र। चक्षुषः आदित्यः तदधिष्ठानदेवता। अनन्तरं भाष्यं पठ। कर्णौ इत्यस्य मूलमन्त्रं पठामि। कर्णौ निरभिद्येतां। कर्णौ इति स्थानं। कर्णौ इति कर्णशब्देन इन्द्रियन्नोच्यते। कर्णशब्देन गोलक उच्यते। अन्वयं पठ। चतुर्थम् अन्वय चतुर्थवाक्यं। कर्णौ इत्युक्ते श्रोत्रगोलकौ इति कोष्ठे दत्तं प्रकोष्ठे। कर्णौ इति श्रोत्रगोलकौ निरभिद्येतां तत्कर्णाभ्यां गोलकाभ्यां श्रोत्रं नाम श्रोत्रेन्द्रियं। श्रोत्रात् दिशः इति तदधिष्ठानदेवता दिग्देवता। एवम् इति मया प्रकोष्ठे उक्तं, तत् अन्वयकारेण उक्तं। एवं सर्वत्र गोलकम् इन्द्रियं तदभिमानी देवः। गोलकम् इन्द्रियं तदभिमानी देवः एतत्त्रयम् उदपद्यत सर्वत्र। अनन्तरं भाष्यमागच्छ। हृदयम् अत एव मया उक्तं मन्त्रः अन्वयः भाष्यम् एकस्मिन्नेव पृष्ठे अस्ति चेत् पठनं सुकरं भवति। मन्त्रं कुत्र अस्ति, अन्वयः कुत्र अस्ति, अंड भाष्यं च अन्यत्र अस्ति। तृतीयं च त्वक् इति। त्वगनन्तरं किमस्ति तत्र? पूर्णविरामो अस्ति भाष्ये। पूर्णविराम अस्तु, पूर्णविरामो भवेत्। पूर्णविराम एव भवेत्। सत्यं, तदेव सत्यं। मन्त्रं पठामः। मन्त्रं त्वं निरभिद्यत अल्पविराम काम। त्वचो लोमानि। त्वंग इति स्थानमेव। त्वचः लोमानि। लोमभ्यः ओषधिवनस्पतयः। अत्र तु कल्पना मात्रं। ओषधिवनस्पतयः ये भूमौ सन्ति प्रपञ्चे, तत्सर्वं विराट् पुरुषस्य लोमानि भवन्ति। ಅಂದರೆ विराट् पुरुषस्य लोमवत् भावना कर्तव्या इति। यथा मनुष्यशरीरे लोमानि सन्ति, लोमकेशयोः भेदम् अवगच्छसि? लोमकेशयोः भेदः अदे तदेव वदामि। केशः शिरसि किमुच्यते? शिरसि रोहन्ति केशाः उच्यन्ते। अन्यत्र शरीरे लोमानि उच्यन्ते। अस्तु, अत्र सर्वत्र शिरसि। त्विक् इत्युक्ते समस्त शरीरे इत्यर्थः। त्वक् इत्युक्ते समस्तशरीरं। समस्तशरीरे त्वचः लोमानि जातानि। तल्लोमभ्यः ओषधिवनस्पतयः। अस्तु, अनन्तरं भाष्यं। हृदयम्। अनन्तरं षष्ठः हृदयम्। हृदयम् इत्यस्य भाष्यकारैरुच्यते अन्तःकरणाधिष्ठानम्। अन्तःकरणाधिष्ठानम् इति न वक्तव्यम्। ओहो, हृदयमिति अन्तःकरणस्य अधिष्ठानम्। अंतःकरणं करणं भवति, हृदयं तस्य स्थानं भवति। हृदयं स्थानं भवति, अधिष्ठानं तु अदे स्थानम् अधिष्ठानं। हृदयम् इति अंतःकरणं, अंतःकरणस्य अधिष्ठानम्। अनन्तरं वाक्यं पठः मनः। आदौ मन्त्रं पठावः। हृदयं निरभिद्यत, तत्र कामा भवेत्। हृदयान् मनः, मनसश्चन्द्रमा इति मन्त्रः। अन्वयेपि तथैवास्ति, न विशेषः। हृदयं निरभिद्यत अस्य अधुना भाष्यं। हृदयं निरभिद्यत इत्युक्ते हृदयं नाम किम्? अन्तःकरणस्य अधिष्ठानं।
न तु अन्तःकरणम्, अन्तःकरणस्य अधिष्ठानम्। अनन्तरं वाक्यं पठ, मनः, मनः इति अन्तःकरणं। तत्र हृदयम् अन्तःकरणम् अधिष्ठानम् एतस्माद् अनन्तरं भाष्ये अल्पविरामो भवेत्, नाट् फुल् स्टाप्, नाट् पूर्णविरामः। मनः अन्तःकरणं, तत्र पूर्णविरामो भवेत्। हृदयं नाम मनसः अधिष्ठानं, मनः तत्र करणं, करणस्य देवः कः अधिष्ठानदेवः, अभिमानी देवः चन्द्रमा, मनसः चन्द्रमा, चन्द्रमा इति भाष्येनोक्तः, किन्तु मन्त्रे अस्ति। अग्रे गच्छावः, अनन्तरवाक्यं मन्त्रं पठावः। मन्त्रे किमस्ति? नाभिः नाभिः निरभिद्यता, अल्पविरामः, नाभिः निरभिद्यता, नाभ्याः अपानः, अपानाद् मृत्युः। नाभि भाष्यं नाभिः इत्युक्ते सर्वप्राणबन्धनस्थानं, नाभि सर्वप्राणानां बन्धनस्थानं। सर्वे प्राणाः तत्र बद्धाः भवन्ति, नाभौ बद्धाः भवन्ति। प्राणापान उदान सत्यं तत्र बद्धाः भवन्ति इत्युक्ते तत् मूलस्थानं। तत्र सर्वे प्राणाः यदि रज्जवः चेत्, एकैकप्राणः रज्जुवदस्ति चेत् सर्वा अपि रज्जवः, ओके, सर्वेपि वक्तुं शक्यते, सर्वे अपि रज्जवः तत्र नाभिस्थाने बद्धाः भवन्ति। कथं? पश्य, उपरि नासिकाभ्यां चलति प्राणः, नासिकाभ्यां चलत् प्राणः, चलन् प्राणः कुत्र गच्छति? नाभिं गच्छति इति विश्वासः जनानां। यद्यपि आधुनिकविज्ञानं तु किमुच्यते, तत् श्वासकोशमेव गच्छति, किन्तु ते मन्यन्ते प्राण इत्युक्ते श्वासमात्रो न भवति, श्वासमात्रो न भवति, तत् शक्तिः अन्तर्विद्यमाना शक्तिरेव प्राणः। अत एव प्राणः नाभिपर्यन्तं गच्छति, नाभौ बद्धो भवति, नाभिपर्यन्तं प्राणः गत्वा बद्धो भवति। अपानोपि नाभौ बद्धो भवति, अपानः अधो गच्छति किन्तु नाभौ बद्धो भवति। प्राण अपान, अनन्तरं प्राणापान समान। समानः किं करोति? समानः इति हृदय अल्ल, उदरे स्थित्वा अन्यस्य पाचनसमर्थः समानः। तत्र जीर्णं कृत्वा उदरे स्थित्वा आहारं जीर्णं कृत्वा रक्तत्वेन परिणामयति, समानाभूत्। समानानन्तरं व्यानः किं कुरुते? व्यानः रक्तं सर्वत्र शरीरे प्रसारयति, रक्तप्रसरणशक्तिः व्यानः। एवं प्राण अपान, प्राणः उपरि, अपानः अधः, समानः मध्ये उदरे, व्यानस्तु समस्तशरीरे रक्तप्रसरणशक्तिः। समस्तशरीरे अस्ति प्राणः। किमुच्यते? सर्वत्र नाडीषु सञ्चरति, नाडीषु रक्तं सञ्चारयति। 4 प्राणाः जाताः, अथ पञ्चमः प्राण अपान समान व्यान उदानः। उदानः कुत्र वर्तते? कंठे अवतिष्ठति इति शास्त्रेण उच्यते। कंठे अवतिष्ठति उदानः इति पञ्चमवायुः। सः किं कुरुते? अन्तकाले एव 4 प्राणाः नयति, शरीरान् नयति। यदा देहं त्यक्त्वा देहान्तरम् अथवा लोकान्तरं गच्छति जीवः देहं त्यक्त्वा लोकान्तरं वा शरीरान्तरं वा गच्छति, तदा
शरीरस्थ सर्वाण्यपि इन्द्रियाणि चतुरः प्राणांश्च चतुरः प्राणान् सर्वाण्यपि इन्द्रियाणि देहात् निष्कृष्य नयति तत् एवं निष्कर्षण समर्थः उदानः पुनः अन्यशरीरे प्रवेशयति च अन्यशरीरे प्रवेश्य तत्र अवस्थापयति अवस्थाप्य स्वयं च तत्र तिष्ठति एवं उदानः कंठे तिष्ठति इति शास्त्रे उच्यते अत्र तु भाष्यकारैरुच्यते सर्वेषां प्राणानां किं तत् स्थानं बन्धनस्थानं सर्वेषां प्राणानां बन्धनस्थानं नाभिः इति किन्तु सर्वेषां न भवति चतुर्णाम् इति वक्तुं शक्यते चतुर्णां प्राणानां बन्धनस्थानं नाभिः पञ्चमस्यापि वक्तुं शक्यते उदानस्यापि कथम् उदानः यद्यपि कंठे तिष्ठति तथापि नाभ्या सम्बद्धो भवति इत्येव वक्तव्यं कुतः नाभ्या सम्बन्ध अभावे नाभेः सम्बन्ध अभावे नाभेः अथवा नाभ्याः सम्बन्ध अभावे किं भवति अवशिष्टप्राणान् कथं नेतुं शक्नोति उदानः चतुरः प्राणान् कथं नेतुं शक्नोति चत्वारो अपि प्राणाः एकत्र नाभौ सम्बद्धाः भवन्ति नाभ्यां बद्धाः भवन्ति अत एव उदानः नाभिं गत्वा उदानोऽपि नाभ्यां सम्बद्धो भवति नाभ्यां स्थित्वा नाभिं गत्वा वा चतुरः अपप्राणानपि गृहीत्वा आदाय निर्गच्छति चतुरः अपि प्राणान् आदाय शरीरात् निर्गच्छति अस्तु नाम भाष्यं पठामः सर्वप्राणबन्धनस्थानं नाभिः निरभिद्यत नाभ्या अपानः भाष्यं पठामि अपानसंयुक्तत्वात् अपानः इति अपानः इत्युक्ते अपानसंयुक्तत्वात् अपान इति पायुविन्द्रियमुच्यते अपानस्तु वायुः अत्र तु करणं वक्तव्यम् अत्र सर्वत्र भाष्यकारैरुक्तम् अधिष्ठानं करणं देवता अधिष्ठानं करणं देवता एतत्त्रयं वक्तव्यम् अत्र तु अपानस्तु करणं न भवति अपानस्तु प्राणः तत्र करणं वक्तव्यम् अत एव भाष्यकारैरुच्यते पश्या अपानसंयुक्तत्वात् अपान इति पायुविन्द्रियमुच्यते तत् विसर्जनेन्द्रियम् उच्यते कुतः अपानशब्देन यद्यपि तत्र पश्य नाभि इति देशः अधिष्ठानं नाभौ अथवा नाभ्यां स्थितं करणं किम् अपानः किन्तु अपानः करणं न भवति अस्तु अपानशब्देन पायुविन्द्रियं ग्राह्यम् इति अपानशब्देन पायुविन्द्रियं ग्राह्यं भाष्यं पठा अपानसंयुक्तत्वात् अपान इति इत्युक्ते अपान इति शब्देन यदा सामान्येन शब्दस्य अर्थो भवति शब्दे प्रयुक्ते तस्य अर्थः एव गृह्यते यथा घटः इत्युक्ते घट एव गृह्यते घटपदार्थः गृह्यते सामान्येन शब्दस्य अर्थ एव गृह्यते किन्तु क्वचित् घट इति शब्दोत्तरः घटः उच्यते चेत् स इति शब्दः घटः इति शब्दं अर्थं न सूचयति शब्दमेव सूचयति अर्थात् निवर्त्य शब्दमात्र सूचनाय इति शब्दः तत्र प्रयुज्यते अत एव अपान इति अपान इत्युक्ते अपानवायुः नोच्यते अपानशब्दः उच्यते भेदः अवगतः पुस्तकम् इत्युक्ते सामान्यतया ग्रन्थो भवति अर्थः पुस्तकं नाम पदार्थो भवति किन्तु पुस्तकमिति इत्युक्ते इति शब्दः इत्यर्थः पुस्तकम् इत्युक्ते पुस्तकमिति शब्दः नपुंसकलिङ्गान्तः इति
पुस्तकम् इति सामान्येन उक्ते पदार्थो भवति। पुस्तकम् इति इत्युक्ते तत्र शब्दः सूच्यते। इति शब्दः तत् पदार्थं शब्दं सूचयति। अत्र अपान इति अपानशब्दं सूचयति। पायिविन्द्रियमुच्यते। अपान इति इत्युक्ते अपान इति अनेन शब्देन, अपान इति शब्देन, अपान इत्यनेन शब्देन पायिविन्द्रियमुच्यते इति भाष्यकारः। अनन्तरं तस्य देवता वक्तव्या। तत्र पायिविन्द्रिय अधिष्ठान देवता वक्तव्या। तस्य अधिष्ठात्री देवता मृत्युः। विसर्जनेन्द्रियस्य पायिविन्द्रियस्य अधिष्ठान देवता मृत्युः। कथमिति विस्तरेण न व्याख्यातं, भाष्यकारैर्न व्याख्यातं, श्रीचरणैरुक्तं किं कन्नडभाषायाम्, अथवा आनन्दगिरिना उक्तं भवेत्। ಕ್ಷಣಂತಿಷ್ಟಹಮೇವ ಪಶ್ಯಾಮಿ. ಅಪಾನವೆನಿಸುತ್ತದೆ. ಅದಕ್ಕೆ ಅಧಿಕೃತವಾದ ದೇವತೆಯು ಮೃತ್ಯು. ಪಂಚಮ ಟಿಪ್ಪಣಂ. ತಸ್ಮಾತ್ ಅಪಾನಃ ಎಂದಾದರೂ ಪಾಠವಿರಬೇಕು, ಇಲ್ಲದಿದ್ದರೆ ತಸ್ಮಾತ್ ಬಿಟ್ಟು ಬಿಡಬಹುದು. ಅದನ್ನು ಆಳುವ ಅಧಿಷ್ಠಾನ ದೇವತಾ, ಅಧಿಷ್ಠಾತೃವಾದ ಅಧಿಷ್ಠಾತೃ ದೇವತಾ ಇತ್ಯುಕ್ತೆ ತತ್ ಪಾಲಕಃ ಇತಿ. ಸಿ ಪಾಲಕಃ ಮೃತ್ಯುದೇವಃ ಕಥಂ ಅಪಾನಸ್ಯ ಪಾಲಕೋ ಭವತಿ, तद् वक्तव्यमासीत्। मृत्यु अपानस्य पालकः मृत्युदेवता इति यमः। यमः अपानस्य पालको कथं भवति? पायुविन्द्रियस्य पालकः। पायुविन्द्रियमनेन किड्नी अपि भवेत् इति भाति। अपानवायुः सत्यम्, अपानवायोः शक्त्या किड्नी अपि चलति इति भाति। वृक्कः, किड्नी इति वृक्कः उच्यते। आनन्दगिरिणा उक्तं किमपि। अपानशब्देन पायिविन्द्रियलक्षणायां सम्बन्धमाह अपान इति एवमेव। तत् मृत्युदेवता अपानशब्दस्य अनेन महेशग्रन्थेन उक्तं किं? न सनग्रन्थः अत्र नास्ति। आनन्दगिरिटीका मात्रम्। ओके, अस्तु। अन्यत्र सर्वविदितः प्रसिद्धः इति मत्वा भाष्यकारैर्वा आनन्दगिरि टीकाकारैर्वा त्यक्तमिति भाति। पूर्वकाले तत् प्रसिद्धं भवेदिति, प्रसिद्धमासीदिति मत्वा सर्वलोकविदितः इति मत्वा न व्याख्यातम्। अस्तु नाम वयमेव कुत्रचित् अन्यत्र ग्रन्थे वा व्याख्याने वा पठित्वा अहं वक्ष्यामि। श्वो वा परश्वो वा वक्ष्यामि। अग्रे गच्छामः। कथं पायुविन्द्रियस्य मृत्युः अथवा यमः अधिष्ठानदेवो भवति ಅಂದರೆ अस्माकं प्राणः पायु इन्द्रिये भवति किं? सामान्येन प्राणः उच्यते। प्राणे सति, प्राणे देहे सति जीवनं भवति। यावत् प्राणं देहे तिष्ठति तावत् जीवनं भवति। प्राणे अपनीते सति मृत्युर्भवति। किन्तु अपानमेव मृत्योस्थानं, मृत्युदेवतास्थानमिति न दृष्टः भवेत् कुत्रचित्। अन्यत्र शास्त्रेषु दृष्ट्वा वक्ष्यामि। अस्तु, अग्रे गच्छामः। यथा अन्यत्र इत्युक्ते यथा अन्यत्रापि तत्तद् अधिष्ठानदेवो भवति, अत्रापि मृत्युशब्देन देवता वक्तव्या, न तु मृत्युशब्देव मरणमिति। तस्य अधिष्ठात्री देवता मृत्युः। मृत्युशब्देन मरणम् इति न मन्तव्यं, मृत्युशब्देन मृत्यु अधिष्ठान देवता इति। यथा अन्यत्रापि देवता एव उक्ता, तथापि अत्र मृत्यु अनन्तरम् अल्पविरामो भवेत्, नाट् फुल् स्टाप्। भाष्ये अग्रे गच्छामः। अग्रे अन्तिमवाक्यं मूलमन्त्रस्य वाक्यं शिश्नं निरभिद्यत शिश्नाद्रेतः रेतसः आपः। अन्वये किमप्यस्ति? अन्वये स
स एव उक्तः, नास्ति विशेषः। भाष्ये किमपि अस्ति। तथा शिश्नं निरभिद्यत। शिश्नम् इत्युक्ते प्रजनन इन्द्रियस्य स्थानमुच्यते, अधिष्ठानं। अधिष्ठानशब्दः, अधिष्ठानशब्दे अधि इति उपसर्गः, उपसर्गे पृथक् कृते स्थानं शब्दो अस्ति तत्र। पश्य, अधि प्लस् स्थानम् अधिष्ठानम् इति, तत्र स्थानमेव अस्ति। अधिष्ठान इति शब्दे अधिशब्दपूर्वक स्थानशब्द एव अस्ति, तत् स्थानमेव सूचयति। अधिष्ठानमिति स्थानं सूचयति। अस्तु, अत्र प्रजननेन्द्रियस्य स्थानं शिश्नम्। इन्द्रियं रेतः। इन्द्रियं किं? तत्र रेतः अस्ति, तदिन्द्रियमुच्यते। रेतो विसर्गार्थत्वात् सः रेतसा उच्यते। ओहो, इन्द्रियं किमर्थमुच्यते? इन्द्रियं रेतः। मूलमन्त्रे किमस्ति? मूलमन्त्रे शिश्नाद्रेतः, शिश्नाद्रेतः, इन्द्रियं रेतः। कुत इत्युक्ते रेतो विसर्गार्थत्वात् सः रेतसा उच्यते। इन्द्रियं रेतः, रेतसः विसर्गार्थम् इन्द्रियमस्ति। इन्द्रियं सर्वस्य इन्द्रियस्य, इन्द्रियम् इत्युक्ते करणं। करणं किमपि कर्मसाधनमेव करणं। कर्म, अत्र रेतः इन्द्रियं चेत् रेतः कर्मसाधनं कथं भवति? इन्द्रियं कथं भवति? अत एव तत्र इन्द्रियमिति तत्र शिश्न अभ्यन्तरं किमपि करणं वक्तव्यम्। अत एव अत्र उच्यते रेतो विसर्गार्थं। विसर्गार्थं या शक्तिः तत् विसर्जनशक्तिः तदिन्द्रियं। विसर्जनशक्ति इन्द्रियं, तत् रेतस्तु विसर्जनविषयः एव भवति। अत एव रेतो विसर्गार्थत्वात् रेतसा सह इन्द्रियमुच्यते। रेतसा सह विसर्जन सामर्थ्यं यदस्ति तदिन्द्रियं रेतसा सह उच्यते। रेतसः किं भवति? आपः। आपः इत्युक्ते तत् रेतद्रवये। रेतसः कस्य? विराट् पुरुषस्य रेतो अस्ति। विराट् पुरुषस्य रेतः, विराट् पुरुषस्य रेतसः आपो देवता। विराट् पुरुषस्य, न तु मनुष्यस्य, न तु अन्यस्य, अन्यप्राणिनः। विराट् पुरुषस्य रेतसः, रेतसः आपः। आपः इति देवता, आपो देवता। देवता, देवता कथम् इति स्पष्टतया नोक्तं, किन्तु अन्यत्र उक्तम् इति भाति। अन्यत्र प्रस्थानत्रये भाष्ये दृष्टे सति अन्यत्र अस्ति। अस्तु नाम, अनेन प्रथमखण्डः समाप्तः। एवं किल? प्रथमखण्डे 4 मन्त्राः सन्ति। 4 अपि मन्त्रान् आहत्य पठामः। आहत्य दृष्टे सति अर्थः विदितो भवति। आदौ किमस्ति? आत्मा वा इदम् एक अग्र आसीत्। आदौ सृष्टेः पूर्वम् आत्ममात्रम् अद्वितीयमासीत्, नान्यत् किञ्चन विशत्। इत्युक्ते अन्यत् चरं वा अचरं वा जडं वा चेतनं वा आत्मातिरिक्तं नासीत्। स आत्मा ईक्षता। ईक्षणपूर्वकं किं? लोकान् सृजायिति। लोकान् अहं सृजै इति चिन्तयित्वा, इति संकल्पं कृत्वा लोकान् असृजत्। आदौ आत्मा आसीत्, चिन्तनम् अकरोत्, संकल्पम् अकरोत् इति प्रथममन्त्रः। प्रथममन्त्रे आत्ममात्रस्य अस्तित्वं तस्य ईक्षणमुच्यते। द्वितीयमन्त्रे लोकाः सृष्टाः। इमान् लोकान् असृजत। अम्बो मरीचिर्मरमापः, एते लोकाः, लोकानां वर्णनमस्ति। तृतीयमन्त्रे पुनरपि ईक्षणपूर्वकं लोकपालानां सृष्टिः। लोकपालान् सृजै इति लोकपालसर्जनसङ्कल्पमात्रं। संकल्पानन्तरं लोकपालसृजनसङ्कल्पानन्तरं किमभूत्? लोकपालानां सृष्टेः पूर्वं विराट् सृष्टिरस्ति। अत एव अद्भ्यः एवं पञ्चभूतेभ्यः पुरुषं समुद्धृत्य अमूर्छयत्। पुरुषः कः? विराट् पुरुषस्य सृष्टिरभूत्।
तृतीयमन्त्रे। चतुर्थमन्त्रे विराट् पुरुषात् किं किम् अधिष्ठानम् इन्द्रियाणि देवता च, अधिष्ठानम् इन्द्रियाणि देवता च। एतत् सर्वं चतुर्थमन्त्रेण। अनेन एतावत्पर्यन्तं किमभूत्? आदौ आत्मा आसीत्, संकल्पपूर्वकं लोकान् सृजति, लोकानन्तरं विराट् पुरुषं सृजति, विराट् पुरुषात् इन्द्रिय अधिष्ठानम् ಅಂದರೆ अधिष्ठानानि ಅಂದರೆ ಸ್ಥಾನಾनि ಇಂದ್ರಿಯಾಣಿ ದೇವತಾಶ್ಚ ಸೃಜತಿ। एतावत्पर्यन्तम् अभूत् सारः। अधुना द्वितीयखण्डं पठामः। द्वितीयखण्डं देवतानां संसारबन्धः। भाष्ये तत्र अवतरणिका नास्ति। सामान्येन मन्त्रस्य अवतरणिका वा अथवा खण्डस्य सम्बन्धोक्तिर्वा उच्यते भाष्यकारेण। सम्बन्धोक्तिः इत्युक्ते पूर्वखण्डस्य अनेन खण्डेन सम्बन्धः। अत्र पूर्वखण्डेन अस्य खण्डस्य सम्बन्धः नोक्तः, साक्षात् मन्त्रस्य व्याख्यानमेव आरब्धं भाष्यकारैः। अत एव आदौ मन्त्रं पठामः। द्वितीयखण्डस्य प्रथममन्त्रं। ता एता देवता सृष्टा अस्मिन् महत्यर्णवे प्रापतन् तमशनाया पिपासाभ्यामन्ववार्जत् ता एनमब्रुवन्नायतनन्न प्रजानीहि यस्मिन् प्रतिष्ठिता अन्नमदामेति। ता एता देवताः। का देवता? सृष्टा देवता। अन्वये पश्य। ता एताः सृष्टाः देवताः। देवताः सृष्टाः इति मन्त्रे अस्ति, तत् एवं कर्तव्यं। सृष्टाः देवता। सृष्टा इति देवताशब्दस्य विशेषणं। सृष्टाः इति देवताशब्दस्य विशेषणं। सृष्टाः देवताः। ता एताः सृष्टाः देवताः किमभूत् तेषाम्? अस्मिन् महत्यर्णवे प्रापतन्। अन्वयं पश्य। मन्त्रं पठित्वा अन्वयं, मन्त्रम् अन्वयं, मन्त्रम् अन्वयम्, एवम् उभयोर्मध्ये किमुच्यते, उभयोर्मध्ये चलनं भवेत्। मन्त्रं किमभूत्? अस्मिन् महत्यर्णवे प्रापतन्। अन्वयं पश्य। ता एता सृष्टाः देवताः अस्मिन् महत्यर्णवे। महार्णवः किं? संसारसमुद्रे प्रापतन्। महार्णवः अर्णवः इति समुद्रः। महार्णवः इत्युक्ते महासमुद्रः। महासमुद्रः कः? समुद्रेषु महा इत्युक्ते बृहदाकारः इति। समुद्राः बहवः सन्ति। समुद्रेषु सर्वेभ्यः महान् कः? सर्वेषु महान् कः? अस्मत्शास्त्रेषु उक्तः संसारसमुद्रः एव। संसारसमुद्रः एव सर्वेभ्यः महान्। कथं? लौकिकसमुद्रस्य तीरमस्ति न वा? तटः अस्ति। लौकिकसमुद्रस्य तटः अस्ति। वयं तु तटे एव वसामः। वयं कुत्र स्मः? तटे एव वसामः। समुद्रे न वसामः। समुद्रस्य तटे एव वसामः। अत एव सर्वेषां समुद्राणां तटः अस्ति, तीरमस्ति। किन्तु अस्य संसारस्य तीरं नास्ति। कुतः? अनाद्यनन्तत्वात्। अयं संसारः अनादि अनन्तः। यथा स्वप्नप्रपञ्चस्य तटमस्ति किम्? स्वप्नप्रपञ्चस्य तटं नाम स्वप्नात् उत्थानमेव, स्वप्नात् जागरणमेव। स्वप्नात् जागरणमेव स्वप्नस्य तटमुच्यते। तटं नाम स्वप्नस्य परिसमाप्तिः। यत्र सागरः समाप्तिमेष्यति तदेव तीरमुच्यते। अत्र संसारसागरस्य स्वप्नरूप अनुभवस्य तटं कुत्र अस्ति? स्वप्नस्य तटं नास्ति। स्वप्नस्य तटं नाम स्वप्नस्य नाशनमेव तटम्। अनादि अनन्तः, स्वयं तु अनादि अनन्तः। एवं संसारोऽपि अनादि अनन्तः। तस्य तीरं नाम ततः जागरणमेव, आत्ममात्रमेव। साक्षिभूत आत्मैव तस्य तटम्। अत एव संसारः अनाद्यनन्तः तीररहितः। अनाद्यनन्तः इत्युक्ते तीररहितः। तीररहितः इत्युक्ते महान् इति वक्तुं शक्यते। कस्समुद्रः सर्वेभ्यः
सर्वेभ्यः महान् इत्युक्ते संसारसागर एव महान्। संसारसमुद्रे प्रापतन्, प्रापतन् इत्युक्ते पतति इत्यस्य भूतकालिकरूपम् अपतन्, अपतत्, अपतन् अपतन् तस्य प्रा इति उपसर्गपूर्वकं प्रापतन्। अस्तु, मन्त्रं पठामि पुनः। एताः सृष्टाः देवताः अस्मिन् महत्यर्णवे प्रापतन्, ते संसारसागरे पतितवन्तः। पतितवत्यः, देवता इति स्त्रीलिङ्गशब्दः, अत एव पतितवन्तः इति न वक्तव्यं, पतितवत्यः इति। कुतः? देवता इति स्त्रीलिङ्गशब्दः। ओ, समयः अभूत्। तम अशनायापि पासाभ्याम् अन्ववार्जत्। संसारे कथम् अपतन्, कथं संसारे पतिताः इत्युच्यते आगामि मन्त्रस्य आगामि वाक्येण। तत्तु श्वो वक्षावः। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम तत्सत्।